ॐ विनायकाय नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ गणेश्वराय नमः ॐ स्कन्दाग्रजाय नमः अव्ययाय नमः ॐ पूताय नमः ॐ दक्षाय नमः ॐ द्विजप्रियाय नमः निगर्भच्छिदे ॐ इन्द्रश्रीप्रदाय नमः ॐ वाणीप्रदाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ शर्वतनयाय नमः ॐ शप्रियाय नमः ॐ सर्वात्मगाय नमः ॐ सृष्टिकर्त्रे नमः ॐ देवाय नमः र्चिताय नमः ॐ शिवाय नमः ॐ शुद्धाय नमः ॐ बुद्धिप्रियाय नमः ॐ शान्दाय नमः ब्रह्मचारिणे नमः ॐ गजाननाय नमः ॐ द्वैमाधुराय नमः ॐ मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशनाय नमः दन्दाय नमः ॐ चतुर्बाहवे नमः ॐ चतुराय नमः ॐ शक्तिसंयुताय नमः ॐ लम्बोदराय नमः ॐ शूर्पकर्णाय नमः ॐ हरै नमः ॐ ब्रह्मविदुत्तमाय नमः ॐ कालाय नमः ॐ गृहपदै नमः ॐ कामिने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ पाशाङ्कुशधराय नमः ॐ चण्डाय नमः ॐ गुणातीताय नमः ॐ निरञ्जनाय नमः ॐ अकल्मषाय नमः ॐ स्वयंसिद्धाय नमः ॐ सिद्धार्चितपदाम्बुजाय नमः ॐ बीजापूरफलासक्ताय नमः ॐ वरदाय नमः ॐ शाश्वताय नमः ॐ कृतिने ॐ द्विजप्रियाय नमः ॐ वीतभयाय नमः ॐ गिदिने नमः ॐ चक्रिणे नमः नमः ॐ श्रीदाय नमः जाय नम ॐलकराय नमः ॐ श्रीपदै नमः ॐ स्तुतिहर्षिताय नमः ॐ कुलाद्रिभेत्रे नमः ॐ जटिलाय नमः ॐ कलिकल्मषनाशनाय नमः ॐ चन्द्रचूडामणै नमः ॐ कान्दाय नमः ॐ नमः ॐ समाहिताय नमः ॐ ॐश्रिताय नमः ॐ श्रीकराय नमः ॐ सौम्याय नमः ॐ भक्तवाञ्छितदायकाय नमः ॐ शान्दाय नमः ॐ कैवल्यसुखदाय नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ ज्ञानिने नमः ॐ दयायुताय नमः ं दान्दाय नमः ॐ ब्रह्मद्वेषविवर्जिताय नमः ॐ प्रमत्तदैत्यभयदाय नमः ॐ श्रीकण्ठाय नमः ॐ विबुधेश्वरा र्चिताय नमः ॐ विधये नागयज्ञोपविधवदे ॐ स्थूलकण्ठाय नमः ॐ स्वयं कर्त्रे नमः ॐ सामघोषप्रियाय नमः ॐ पराय नमः ॐ स्थूलतुण्डाय नमः ॐ अग्रण्ये नमः धीराय नमः ॐ वागीशाय नमः ॐ सिद्धिदायकाय नमः ॐ दुर्वाबिल्प्रियाय नमः ॐ अव्यक्तममूर्तये नमः ॐ नमः ॐ शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुगमानसाय नमः ॐ स्वलावण्यसुधासारजितमन्मथविग्रहाय नमः ॐ समस्तजगदाधाराय नमः ॐ मायिने नमः ॐ मूषकवाहनाय नमः ॐ हृष्टाय नमः ॐ तुष्टाय नमः ॐ प्रसन्नात्मनी नमः ॐ सर्वसिद्धिप्रदायकाय नमः